तस्तो नमो भगवते वासुदेवाय श्रीमद्भागवत महापुराणं तृतीय स्कंध अथ प्रथम अध्याय श्री शुक उवाच एवमेतत्पुरा पृष्ठो मैत्रेयो भगवान् किल क्षेत्रापणं प्रविष्टेन त्यक्त्वा स्वगृहमृत्य धीमत् यद्वा अयं मन्त्रकृद्वो भगवान् अखिलेश्वरः पौरवेन्द्रगृहं हित्वा प्रविवेशात्मसात्कृतं राजोवाच कुत्रक्षत्रुर्भगवता मैत्रेयेण ससङ्गमः कदा वा स संवाद एतद्वर्णनयः प्रभो न ह्यल्पार्थोदयस्तस्य विदुरस्यामलात्मनः तस्मिन् वरीयसी प्रश्न साधुबाधोपबृंहितः श्रुतोवाच स एव मृषिवर्षोऽयं पृष्ठो राज्ञा परीक्षिता प्रत्याहतं सुबहुवित् प्रीतात्मा श्रूयतामिति श्रीशुक उवाच यदा तु राजा स्वसुता न साधुन् पुष्णन्न धर्मेण विनष्टदृष्टिः भ्रातुर्यभीष्टस्य सुतान् विबन्धून् प्रवेश्य लाक्षाभवने ददाह यदा सभायां कुरुदेव देव्याः केशाभिमर्शं सुतकर्म गर्ह्यं न वारयामास नृपशुष्णायाः स्वाश्रैर्हरन्त्यः कुचकुङ्कुमानि द्यूते त्वधर्मेण जितस्य साधो सत्यावलम्बस्य वनागतस्य नयाचतो दात् समयेन दायं त्वमो जुषाणो यदजातशत्रुः यदा च पार्थ प्रहितः सभायां जगद्गुरुर्यानि जगाद कृष्णः न तानि पुंसामृतायनानि राजोरुमेणे क्षतपुण्यलेशः यदोपहूतो भवनं प्रविष्टो मन्त्राय पृष्टः किल पूर्वजेन अथाह तन्मन्त्रदृशां वरीयान् यन्मन्त्रिणो वैदुरिकं वदन्ति अजातशत्रुः प्रतियच्छदायं तितिक्षतो दुर्विषयं तवागः सहानुजो यत्र वृकोदराहि स्वसन्दृशाय त्वमलं बिभेषि पार्थांस्तु देवो भगवान् मुकुन्दो गृहीतवान् सक्षति देवदेवः आस्ते स्वपुर्यां यदुदेव देवो विनिर्जिता शेष निर्देव देवः स एष दोष पुरुषद्विडास्ते गृहान् प्रविष्टो यमपत्यमत्या पुष्णा श्रीकृष्णाद्विमुखो गतश्रीस्त्यजाश्वैशं त्यजाश्वशैवं कुलकौशलाय इत्युचिवांस्तत्र सुयोधनेन प्रवृद्धकोपस्फुरिताधरेण असत्कृतः संस्पृहणीय शीलः क्षताशकर्णानुजमौ सौबलेन कयेन मत्रोपजुहाव जिह्मं दास्यः सुतं यद् बलिनैव पुष्टः तस्मिन् प्रतीपः परकृत्य आस्ते निर्वास्यतामासु पुरा श्वशानः स्वयतमत्युल्बणकर्णबाणैः धातुः पुरो मर्मसुताडितोऽपि स्वयं धनुर्द्वारि निधाय मायां गतव्यथो या दुरुमानयानः स निर्गतः कौरवपुण्यलब्धो गजाहया तीर्थपदपदानि अन्वाक्रमत्पुण्यचिकीर्षयोर्व्यां स्वधिष्ठितो यानि सहस्रमूर्तिः पुरेषु पुण्योपवनाद्रिकुञ्जे स्वपं कतो येषु सरित्सरहसुः अनन्तलिङ्गैः समलङ्कृतेषु चचारतीर्थायतनेष्वनन्यः गां पर्यटनमेध्य विविक्तवृत्तिः सदा पुतोधः शयनो वधूतः अलक्षितः स्वैरवधूतवेषो व्रतानि चेरे हरितोषणानि इत्थं व्रजन् भारतमेव वर्षं कालेन यावद् गतवान् प्रभासं तावत् छसाशक्षितिमेकचक्रा मेकातपत्रामदितेन पार्थः तत्रार्थ सुश्रावसुहृद्विनष्टिं वनं यथा वेणुजवन्निसंश्रयं संस्पर्धया दग्धमथानुशोचन् सरस्वतीं प्रत्यगियाय तूष्णीं तस्यां चित्रितस्यो सनसो मनोषे पृथोरथाग्नेरसितस्य वैवाय तीर्थं सुदासस्य गवां गुहस्य यस्राद्देवस्य स आशी सेवे अन्यानि चेह द्विजदेवदेवैः कृतानि नानायतनानि विष्णो प्रत्यङ्गमुख्याङ्कितमन्दिराणि यदर्शनात् कृष्णमनुस्मरन्ति ततस्त्वतिव्रज सुराष्ट्रमृधं सौवीरमत्स्यान्
कुरुजाङ्गलांश कालेन तावद् यमुनामुपेत्य ततो धवं भागवतं ददर्श स वासुदेवानुचरं प्रशान्तं बृहस्पतेः प्राक्तनयं प्रतीतम् आलिङ्ग्य गाढं प्रणयेन भद्रं स्वानाम पृच्छद् भगवत्प्रधानां क्वचित् पुराणौ पुरुषौ स्वनाभ्य पाद्मानुवृत्तेः किलावतीर्णौ आशात ऊर्व्यः कुशलं विधाय कृतक्षणौ कुशलं शूरगेः क्वचित् गुरूणां परमः सुरिन्तो क्वचित् गुरूणां परमाश्वरिन्दो भामसहास्ते सुखमङ्गशौरिः यो वैश्वश्रीणां पितृवद् ददाति वरान् वदान्यो वरतर्पणेन क्वचित् वरोथाधिपतिर्यदूनां प्रद्युम्नहास्ते सुखमङ्गवीरः यं रुक्मिणे भगवतो विलेभे आराध्य विप्रान् स्मरमादिसर्गे क्वचित् सुखं सा त्वत्वृष्णिभोज दासार्हकाणामधिपसहास्ते यमभ्यसीञ्च छतपत्रनेत्रो निर्पासनासां परिहृत्य दूरात् क्वचित् धरे हे सौम्य सुतः सदृक्ष आस्ते गृणीरथिनां साधु साम्बः अश्रुतयं जाम्बुवती व्रताढ्या देवं गुहं योऽम्बिकया धृतोऽग्रे क्षेमं स क्वचिद्युयुधान आस्ते य फाल्गुनान् लब्धधनुरहस्यः लेभेन्द्र साधोक्ष सेवयैव गतिं तदीयां यतिभिर्दुरापां क्वचिद्बुधस्वस्त्यनमिव आस्ते सुफल्कपुत्रो भगवत्प्रपन्नः य कृष्णपादाङ्कितं मार्गपांशु स्वचेष्टता प्रेम विभिन्नधैर्यः क्वचित् शिवं देवकभोजपुत्र्या विष्णुप्रजाया इव देवमातुः या वै स्वगर्भेण दधार देवं त्रयी यथा यज्ञवितानमर्थम् अपि सुधास्ते भगवान् सुखं वो यशा तुतां कामदुभो निरुद्धः यमामनन्ति स्म शब्दयोनिं मनोमयं सप्ततुरीयतत्वम् अपि सुधन्ये च निजात्मदैव मनन्यवृत्त्या समनुवृताय हृदि कसत्यात्मज चारुदेष्ण गदादयः स्वस्ति चरन्ति सौम्य अपि स्वदोर्भ्यां विजयाच्युताभ्यां धर्मेण धर्मः परिपाति सेतुं दुर्योधनौ तप्यत यत् सभायां साम्राज्यलक्ष्म्या विजयानुवृत्त्या किं वा कृता घे शोभमत्यमर्षि भीमो हि वद्दीर्घतमं व्यमुञ्चद यस्याङ्घ्रिपातं रणभूर्णसेहे मार्गं गदायाः शरतो विचित्रं क्वचिद्यशोधारथयूथपानां गाण्डीवधनुपरतारिरास्ते अलक्षितो यच्छरकूटगूढो माया किरातो गिरिशस्तु तोष यमाभूतस्वितनयौ पृथायाः पार्थैर्भृतौ पक्ष्मभिरक्षिणीव यमाभूतस्वितनयौ पृथायाः पार्थैर्भृतौ पक्ष्मभिरक्षिणीव रेमात उद्दाय मृधेश्वरिथं परात् सुपर्णाभिव वज्रीवक्त्रात् अहो पृथापि ध्रियतेर्भकार्थे राजर्षिपरेण विनापि तेन यस्ते कबीरो धीरथो विजिज्ञे धनुर्द्वितीयः ककुभस्ततः स्रः सौम्यानुशोचे तमधः पतन्तं भ्रात्रे परेताय विदुद्रुहेयः निर्यापितो येन सुहृत्स्वपुर्या अहं सुपुत्रान् समनुव्रतेन स्वहं हरिर्मर्त्यविडम्बनेन दृशो नृणां चालयतो विधातुः नान्योपलक्ष्य पदवीं प्रसादा चरामि पश्यन् गतविस्मयोत्र नूनं नृपाणां त्रिमधुरपथानां महिं मुहोश्चालयतां च मुभिः वदात् प्रपन्नार्ति जिहीर्षयेषो अपिपेक्षताघं भगवान् कुरूणाम् अजस्य जन्मोत्पथनाशनाय कर्माणि कर्तुर्ग्रहणाय पुंसां नन्दन्यथा कोऽर्हति देहयोगं परो गुणानामुत कर्मतन्त्रं तस्य प्रपन्नाखिलोकपाना मवास्थितानामनुशासनेषु अर्थाय जातस्य यदुद्व अर्थाय जातस्य यदुस्वदस्य वार्तां सखे कीर्तय तीर्थकीर्तेः इति श्रीमद्भागवतमा प्राणिपारंशं सन्तायं तृतीयस्कन्धे विरोधवसमादि प्रथमोदया श्रीहरये नमः श्रीकृष्णगोविन्द हरे मुरारे हे नाथ नारायण वासुदेव जीवे पिबस्वामृतमेत देव गोविन्द दामोदर माधवेति अथ द्वितीयोऽध्यायः श्रीशुकोवाच इति भागवतः पृष्ठक्षत्रावार्तां प्रियाश्रयां प्रतिभक्तुं न चोत्सेह औत्कण्ठ्यात् स्मारितेश्वरः य पञ्चहायनो मात्रा प्रातराशाय चायाचितः तन्नै छद्रचयन यस्य सपर्यां बाललीलया सकथं शिवया तस्य कालेन जरसङ्गतः पृष्ठो वार्तां प्रति ब्रूयात् भर्तुः पादावनुस्मरन् समुहूर्तमभूत्तूष्णीं कृष्णाङ्घ्रिसुदयाभृजं तीव्रेण भक्तियोगेन निमग्नः साधुनिर्वृतः
पुलकोत भिन्न सर्वांगो मुंचन मील दृशा शुच पूर्णार्थो लक्षितस्तेन स्नेह प्रसर संप्लुत शनकैर्भगवल्लोकं नृलोकं पुनरागतः विमृज्य नेत्रे विदुरं प्रत्याहोद्धव उत्स्मयन् उद्धव उवाच कृष्णाद्युमणिनिं लोचे गीर्णेश्वजगरेण किं नः कुशलं ब्रूयां गतश्रीषु गृहेष्वहं दुर्भगो गत लोकोऽयं यदवो नितरामपि ये संवसन्तो न विदुर हरिमेना इवोडुवम् इङ्गितज्ञः पुरो प्रौढा एका रामाश्च सात्वतः सात्वतामृषभं सर्वे भूतावासमसं भूतावास समं सत देवस्य मायया स्पृष्टा ये चान्य दशदासितः भ्रामिते धीर तद्वाक्ये रात्मन्युक्तात् मनोहरौ प्रदर्श्या तप्त तपसा मवितृप्त दृशानृणाम् आदायान्तर्धाद्यस्तु स्वबिम्बं लोकलोचनं यन्मर्त्यलीलौ पैकं स्वयोग मायाबलं दर्शयता गृहीतं विस्मापनं स्वस्य च सौभगर्धे परं पदं भूषणभूषणाङ्गं यद्धर्मशूनुर्वत राजसूये निरीक्ष दृक् स्वस्थेनं त्रिलोकः काष्ठेन चादेह गतं विधातु रर्वाक्श्रितौ कौशलमित्यमन्यत यस्यानुराग पुतहासराश लीलावलोक प्रतिलब्धमानः ब्रजस्त्रियो दृग्भिरनु प्रवृत्त धियो भतस्तुः किल कृत्याशेषः स्वशान्तरूपे स्वितरै हे स्वरूपैरभ्यर्ध्यमाने स्वनुकम्पिता तमा परावरेषो मदंशयुक्तो यजोऽपि जातो भगवान् यथा अग्निः मां खेदयत्ते तदजस्य जन्म विडम्बनं यद्वसुदेवगेः व्रजे च वासोरिभया दिवस स्वयं पुराद्देवासीत् द्यदनन्त द्यदनन्त वीर्यः दुनोति चेत् स्मरतो मम एतद् यदा पादावभिवन्द्य पित्रोः ताताम्बकं साधुरुशङ्कितानां प्रसीदतां लोकृतनिष्कृतीनां को वा अमुष्याङ्घ्रिसरोजरेणुं विस्मर्तु निशीत पुमान् विजिघ्रन् यो विस्फुरद्भू विटपेन भूमेर्भारं कृतान्तेन तिरस्कार दृष्टा भवद्भिर्ननु राजसूये चैद्यस्य कृष्णं दिशतोऽपि सिद्धिः यां योगिनः संस्पृहयन्ति सम्यग् योगेन कस्तद् विरहं सहेत् तथैव चान्ये नरलोकवीरा या हवे कृष्णमुखारविन्दं नेत्रैः पिबन्तो नयनाभिरामं पार्थास्त्रपूतः पद्मा पुरस्य स्वयं स्वशाम्यातिशयस्त्रधीशः स्वरा स्वराज्यलक्ष्म्याप्त समस्तकामः बलिं हरद्भिश्चरलोकपालैः किरीटकोट्यो वितपादपीठः ततस्य कैङ्कर्यमलं भृतान्तो विग्लापयत्यङ्ग यदुग्रसेनं तिष्ठन्निशरणं परमेष्ठीधीष्णे न्यबोधयद्देव निभा निधारयेति अहो बकीयं स्तनकालकूटं जिघांसयापायदपि साध्वी लीभे गतिं धातृचितां ततोऽन्यं कम्बादयालुं शरणं व्रजे मन्ये सुधान् भागवतां स्यधीशे संरम्भमार्गाभिनिविष्टचित्तां यं संयुगे चक्षतताश्च पुत्र मंसे सुनाभा युधमा पतन्तं वसुदेवस्य देवज्ञां जातो भोजेन्द्रबन्धने चिकीर्षुर्भगवानस्य समजेनाभियाचितः ततो नन्दव्रजमितः पित्रा कंसात् बिभ्यता एकादशसमास्तत्र गूढाचिः समसबलो वसत् परितो वत्स पैर्वत्सां चारयन् विहरद्भ्यो यं गोपवने कूजत् द्विजग्मंसं द्विजसङ्कुतिकुलिताङ्घ्रिपे कौमारीं दर्शयं श्रेष्ठां प्रेक्षणीयां व्रजौकसां रुदन्दिव हसन्मुग्ध बालसिंहावलोकनः स एव गोधनं लक्ष्म्या निकेतं शितगोभृशं चारयन्नन्गान् गोपान् रणद्वेणु ररीरमद् प्रयुक्तान् भजराजेन मायिनः कामरूपिणः लीलयाभ्यनुदतांस्तान् बालः क्रीडनकानिव विपन्नान् विषपानेन निगृह्य भुजगाधिपम् उत्थाप्यापायद् गावस्तत्त्वोऽयं प्रकृतिस्थितम् अयाजयद् गोसवेन गोपराजं दिगोत्तमे वित्तस्य चोरभारस्य चिकीर्षन् सद्व्ययं विभो वर्षतीव्रे वृदः कोपाद् भग्नमानेति विह्वलः गोत्रलीला तपत्रेण त्रातो भद्रानुगृह्णता शरच्छशिखरैर्मिष्टं मानयन् रजनीमुखं गायन् कलपदं रेमे स्त्रीणां मण्डलमण्डनः शरच्छशिखरैर्मिष्टं मानयन् रजनीमुखं
गायन कलपदं रेमे स्त्रीणां मण्डलमण्डनः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे विदुरोद्धवसंवाद द्वितीयाध्यायः श्रीहरये नमः। श्रीकृष्णगोविन्द हरे मुरारे हे नाथ नारायण वासुदेव जिहे पिबस्वामृतमेतदेव गोविन्द दामोदर माधवेति। गोविन्द गोविन्द हरे मुरारे गोविन्द गोविन्द मुकुन्द कृष्ण गोविन्द गोविन्द रथांग पाणे गोविन्द दामोदर माधवेति। ओं वंदे देवमुनापति सुरगुरु वंदे जगदकारण वंदे पन्नगभूषण मृगधर वंदे पशूना पति वंदे सुरशाक वनयन वंदे मुकुंद प्रिय वंदे भक्तजनाश्रीच भरण वंदे शिव शंकर हरे हरे राधे श्याम राधे श्याम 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 राधे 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 कृष्ण राधे कृष्ण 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 राधे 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 श्याम राधे श्याम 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 राधे राधे कृष्ण कृष्ण राधे राधे हरे राम हरे राम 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 हरे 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 कृष्ण कृष्ण हरे राधे श्याम राधे श्याम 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 राधे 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 कृष्ण राधे कृष्ण Radhe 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 Rad
सृष्टि ईश्वर को शंको ना हो तुम ना मेरा ईश्वर सभी को ना हो तुम ना मेरा ईश्वर सभी को ना सृष्टि हो ईश्वर को शंको ना हो तुम ना मेरा ईश्वर सभी को ना हो तुम ना मेरा ईश्वर सभी को ना सृष्टि हो ईश्वर को शंको ना सृष्टि हो ईश्वर को शंको हरे हरे
बोलिए श्री वृंदावन।